ॐ प्रथमचरित्रस्य ब्रह्मा ऋषिः महाकाली देवता गायत्री छन्दः नन्दाशक्तिः रक्तदन्तिका बीजम् अग्निस्तत्त्वं ऋग्वेदस्वरूपं श्रीमहाकाली प्रीत्यर्थे प्रथमचरित्रजपे विनियोगः ध्यानम् खड्गं चक्रगदेषु चापपरिघान् शूलं वसुण्डीं शिरः शङ्खं सन्ददतीं करे स्त्रिनयनां सर्वाङ्गभूषावृतां नीलास्मद्युतिवास्यपाददशकां शेवे महाकालिकां यामस्तौ स्तपिते हरौ कमलजो हन्तुं मधुं कैटभाम् ॐ नमः चण्डिकायै ॐ ऐं मार्कण्डेय उवाच सावर्णिः सूर्यतनयो यो मनुकथ्यजेष्टमः निशामय तदुत्पत्तिं विस्तराद्गततो मम महामायानुभावेन यथा मन्वन्तराधिपः स बभूव महाभागः सावर्णिस्तनयो रवेः स्वारोतिशेन्तरे पूर्वं चैत्रवंशसमुद्भवः सुरथो नाम राजाभूत् समस्ते क्षितिमण्डले तस्य पालयतः सम्यक् प्रजाः पुत्राणि बहुरशान् बभूवुः शत्रवो भूपाः कोलाविध्वंसिनस्तदा तस्य तैरभवद्युद्धमतिप्रबलदण्डिनः न्यूनैरपि शतैर्युद्धे कोलाविध्वंसिविर्जितः ततः स्वपुरमायातो निजदेशाधिपोऽभवत् आक्रान्तः स महाभागस्तैस्तदा प्रबलारिभिः अमात्यैर्बलिभिर्दुष्टैर्दुर्बलस्य दुरात्मभिः कोशो बलं चापहृतं तत्रापि स्वपुरे ततो मृगया व्याजेन ऋतस्वाम्यः स भूपति एकाकी हयमारीह्य जगाम गहनं वनं स तत्राश्रममद्राक्षे द्विजवर्यस्य मेधसः प्रशान्तस्वापदाकीर्णं मुनिशिष्योपशोभिताम् तस्थौ कञ्चित्सकालं च मुनिना तेन सत्कृतः इतश्चेतस्य विचरंस्तस्मिन् मुनिवराश्रमे शोचिन्तय तदा तत्र ममत्वाकृष्टचेतनः मत्पूर्वैः पालितं पूर्वं मया हीनं पुरं हितात् मद्भृत्यैस्तैरसद्भृत्यैर्धर्मतः पाल्यते न वा न जाने स प्रधानो मे शूरः अस्ति सदा मदः मम वैरिव संयातः कान् भोगानुपलप्स्यते ये ममानुगता नित्यं प्रसादाधनभोजनैः अनुवृत्तिं ध्रुवन्तेद्य कुर्वन्त्यन्यमहीभृताम् असम्यग्व्यशीलैस्तैः कुर्वद्वेषततं व्ययं सञ्चितः सोऽति दुःखेन क्षयं कोशो गमिष्यति एतच्चान्यच्च सततं चिन्तयामास पार्थिवः तत्र विप्राश्रमाभ्यासे वैश्वमेकं ददर्शसः सपृष्टस्तेन कस्तम्भो हेतुश्चागमनेत्रकः शशोक इव कस्मात् त्वं दुर्मना इव लक्ष्यसे इत्याकर्णवचस्तस्य भूपतेः प्रणयोदितां प्रत्युवाच सतं वैश्यः प्रश्रयावनतो नृपां वैश्य उवाच समाधिर्नाम वैश्योऽहमुत्पन्नो धनिनाङ्कुले पुत्रदारे निरस्तश्च धनलोभादसाधुभिः विहीनः स धनैर्दारैः पुत्रैरादाय मे धनं वनमभ्यागतो दुःखी निरस्तस्साप्तबन्धुभिः सोऽहं न वेद्मि पुत्राणां कुशलात्मिकां प्रवृत्तिं स्वजनानां च दाराणां चात्र संस्थितः किन्नु तेषां गृहे क्षेममक्षेमं किं नु साम्प्रतां कथं ते किं नु सद्वृत्ताः दुर्वृत्ताः किं नु मे श्रुताः राजोवाच यैर्निरस्तो भवान् लुब्धैः पुत्रदारादिभिर्धनैः तेषु किं भवतः स्नेहमनुबध्नाति मानसां वैश्य उवाच एवमेतद्यथा प्राह भवानस्मद्गतं वचः किं करोमि न बध्नाति मम निष्ठुरतां मनः यैः सन्त्यज्यापि तृष्णेऽहं धनलुब्धैर्निराकृतः पतिस्वजनहार्दं च हार्दितेष्वेव मे मनः किमेतन्नाभिजानामि जानन्नपि महामते यत्प्रेमप्रवणं चित्तं विगुणेष्वपि बन्धुषु तेषां कृते मे निःश्वासो दौर्मनस्यं च जायते करोमि किं यन्न मनस्ते स्वप्रीतिषु निष्ठुरां मार्कण्डेय उवाच ततस्तौ शयितौ विप्रातं मुनिं समुपस्थितौ समाधिर्नाम वैश्योऽसौ स च पार्थिवसत्तमः
कृत्वा तूतो यथा न्यायं यथार्यं तेन संविदाम् उपविष्टौ कथा काश्चित् चक्रतुर्वैश्यपार्थिवौ राजोवाच भगवस्त्वामहं प्रष्टुमिच्छाम्येकं वदस्वतात् दुःखाय यन्मे मनसा स्वच्चित्ताय ततां विना मम त्वं गतराज्यस्य राज्याङ्गे स्वकुलेष्वपि जानतोऽपि यथाज्ञस्य किमेतन्मुनिषत्तम अयं च निकृतः पुत्रैर्दारैर्वृत्तैस्तथोज्झितः स्वजनेन च सन्तक्तस्तेषु हार्दी तथाप्यते एवमेष तथाहं च द्वावप्यत्यन्तदुःखितौ दृष्टदोषेऽपि विषये मम त्वाकृष्टमानसौ तत्किमेतन्महाभाग यन्मोहो ज्ञानिनोरपि ममास्य च भवत्ते सा विवेकान्दस्य मूढता ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे विषयश्च महाभाग याति चैवं पृथक् पृथक् दिवान्दाः प्राणिना केचित् रात्रावन्दास्तथा परे केचित् दिवा तथा रात्रौ प्राणिनस्तुल्यतिष्ठयः ज्ञानिनो मनुजाः सत्यं किं तु तेन हि केवलं यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादयः ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणां च यत्तेषां तुल्यमन्यत्तथोभयोः ज्ञानेऽपि सति पश्येतान् पतङ्गान् सापचञ्चुषो कणमोक्षादितान् मोहात् पीड्यमानानपि क्षुधा मानुषा मनुजा व्याघ्र साभिलाषाः श्रुतान् प्रति लोभात् प्रत्युपकाराय नन्वेतान् किं न पश्यति ममातीर्ममता वर्ते मोहगर्ते निपातिताः महामाया प्रभावेण संसारस्थितिकारिणा तन्नात्र विस्मयाकार्यो योगनिद्रा जगत्पतेः महामाया हरेस्तैषा तया सम्मुह्यते जगत् ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रयच्छति तया विसृजते विश्वं जगते तच्चराचरां शैषा प्रसन्ना वरदा नृणां भवति मुक्तये सा विद्या परमा मुक्तिर्हेतुभूता सनातनी संसारबन्धहेतुः सा सैव सर्वेश्वरेश्वरी राजोवाच भगवन् का हि सा देवी महामायेति यां भवान् ब्रवीति कथमुत्पन्ना सा कर्मा स्यात् किं द्विजः यत्प्रभावात् सा देवी यत्स्वरूपा यदुद्भवा तत्सर्वं श्रोतुमिच्छामि तत्तो ब्रह्मविदाम्बरा ऋषिरुवाच नित्यैव सा जगन्मूर्तिस्तया सर्वमिदं तथां तथापि तत्समुत्पत्तिर्बहुधा श्रूयतां मम देवानां कार्यसिद्ध्यर्थमाविर्भवति सा यदा उत्पन्नेति तदा लोके सा नित्याप्यभिधीयते योगनिद्रां यदा विष्णुर्जगत्ते कारणविकृते आस्तीर्यसे समभजत् कल्पान्ते भगवान् प्रभुः तदा द्वावसुरो घोरौ विख्यातौ मधुकैटभौ विष्णुकर्णमलोद्भूतौ हन्तुं ब्रह्माण्डमुद्यतौ सनाभिकमले विष्णोः स्थितो ब्रह्मा प्रजापतिः दृष्ट्वा तावसुरो चोग्रौ प्रसुप्तं च जनार्दनां तुष्टावयोगनिद्रां तामेकाग्रार्दय स्थितः विबोधनार्थाय हरेर्हरिनेत्रकृतालयां विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णोरतुलां तेजसा प्रभुः ब्रह्मोवाच त्वं स्वाहा त्वं सुधा त्वं हि वषट्कारस्वरात्मिका सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्यायानुच्चार्या विशेषतः त्वमेव सन्ध्या सावित्री त्वं देवी जननी परा त्वयैतद्धार्यते विश्वं त्वयैतत्सृजते जगत् त्वयैतत्पाल्यते देवी त्वमस्यन्ते च सर्वदा विशिष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संवृत्तिरूपान्ते जगतोऽस्य जगन्मये महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवी महासुरी प्रकृतिस्तं च सर्वस्य गुणत्रयविभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिस्सदारुणा त्वं श्रीस्त्वमीश्वरी तं ह्रीस्तं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तथा तुष्टिस्त्वं शान्तिक्षान्तिरेव च खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्खिनी चापिनी बाणा वसुण्डी परिघायुधा सौम्या सौम्यतरा शेषा सौम्ये व्यस्तति सुन्दरी परा पराणां परमा त्वमेव परमेश्वरी यच्च किञ्चित् क्वचिदस्तु सदसद्वाखिलात्मिके तस्य सर्वस्य या शक्तिः सा तं किं स्तूयसे तथा
यया तया जगत्स्रष्टा जगत्पात्यति यो जगात् सोऽपि निद्रावसां नीता कस्त्वां स्तोतुमिहेश्वरः विष्णोः शरीरग्रहणमहमीशान एव च कारितास्ते यतो तस्त्वां कस्तोतुं शक्तिमान् भवेत् सा त्वमित्थं प्रभावैः स्वैरुदारे देवि संस्तुता मोहयेतो दुरादर्शा वसुरौ मधुकैटभौ प्रबोधं जगत्स्वामी नीयतामच्युतो लघौ बोधस्य कीर्तामस्य हन्तुमेतो महासुरौ ऋषिरुवाच एवं स्तुता तदा देवी तामसी तत्र वेदसा विष्णोः प्रबोधनार्थाय निहन्तुं मधुकैटभौ नेत्रास्य नासिका बाहुहृदयेभ्यस्तथोर्षः निर्गम्य दर्शने तस्थौ ब्रह्मणो व्यक्तजन्मनः उत्तस्थौ च जगन्नाथस्तया मुक्तो जनार्दनः एकार्णवे हि शयनात् ततः सदधिषे ततौ मधुकैटभौ दुरात्मानवतिवीर्यपराक्रमौ क्रोधरक्ते क्षणावत्तुं ब्रह्माणं जनितोद्यमौ समुत्थाय ततस्ताभ्यां युधे भगवान् हरिः पञ्चवर्षसहस्राणि बाहुप्रहरणो विभुः तावप्यतिबलोन्मत्तौ महामाया विमोहितौ उक्तवन्तो वरुस्मत्तो म्रियतामिति केशवां श्रीभगवानुवाच भवेतामद्य मे तुष्ट मम वद्यावुवावपि किमन्येन वरेणात्र एतावद्विवृतं मम ऋषिरुवाच वञ्चिताभ्यामिति तदा सर्वमापोमयं जगात् विलोक्यताभ्यां गदितो भगवान् कमलेक्षणः आवां जहीन यत्रोर्वी सलिलेन परिप्लुता ऋषिरुवाच तथेदुक्ता भगवता शङ्खचक्रगदाभृता कृत्वा चक्रेण वैच्छिन्ने जगने शिरसि तयोः एवमेषा समुत्पन्ना ब्रह्मणा संस्तुता स्वयं प्रभावमस्या देव्यास्तु भूयः शृणु वदामि ते ऐं ओ